ॐ तद्विष्णु परमं पदं सदा पश्यन्ति सूरयं देवीवश्च क्षिप्रात् तं विष्णवे नमो नारायणाय नमः। सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसिरुहेक्षणं सौहारवक्षस्थलकौत्सुभाश्रियं नमामि विष्णुं शिरसा चतुर्भुजम्। ॐ नमः विष्णवे नमो नारायणाय नमः। कस्तूरीतिलकं ललाटपटले वक्षस्थले कौत्सुभं नासाग्रे गजमौक्तिकं करतले वेणुकरकङ्कणं सर्वाङ्गे हरिचन्दनसुललितं कण्ठे च मुकुतावली गोपस्त्रीपरिवेष्टित विजयते श्रीगोपालचूडामणिः। ॐ नमो भगवते वासुदेवाय नमः।